दशदैवैति ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु। पुष्पादाय गणपति ध्यानं कुर्यात्। ओम लंबोदरं परमसुन्दरमेकदन्तं दीनाम्बरं त्रिनयनं परमं पवित्रं उद्यादिवाकरदीपोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। श्रीमन्महागणाधिपतये नमः। सिद्धि बुद्धि लाभ शुभ सहिताय नमः। ज्ञानं समर्पयामि नमः। जलपाद्योरपाद्यां जलहरोर्घ्यां मुखीराचमनीयां सर्वाङ्गे स्नानं नमो गणेभ्यो गणपति वसवो नमो नमो व्रातेभ्यो व्रातपति वसवो नमो नमो ग्रसेभ्यो ग्रसपति वसवो नमो नमो विरूपेभ्यो विश्वरूपे वसवो नमो नमः। नमस्ते गणपतये त्वमेव प्रत्यक्षां दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हृदं वस्मि सत्यं वस्मि अवतम्माम् अवतारम् अवश्रोतारम् अवदातारम् अवधातारम् अवागोदानम् अवशिष्याम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवतोर्ध्वातात् अवाकरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं ततिष्ठति सर्वं जगदिदं तयलयमे सति सर्वं जगदिदं सम्प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारास्तमोषेद्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम गणादीन् पूर्वमुच्चार्य वर्णादीस्तदनन्तर अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनोस्वरूपम् गकारः पूर्वरूपम् मकारो मध्यमरूपम् अनुस्वारः शान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्तानं सहिता सन्धिः सहिता गणेशविद्या गणकर्षिः निचन्द्रागायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो रुद्रः प्रचोदयात्। एकदन्तं चतुर्हस्तं आसमाकुशधारणं रथं च वरदं हस्तैर्बिभ्राणमूषकध्वजं रक्तं लम्बोदरशूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमुच्यतम् आविर्भूतं च सस्यादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते तो लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमदानि गर्भधमादमदासि गर्भधम्मा। नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय
पराय परमात्मने लंबोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्राधरं देव विघ्नाभ्योः विनाशनम् ॐ ह्रां ह्रीं ह्रौं ह्रैं ह्रौं ह्रः हीरम्बाय नमो नमः सर्वसिद्धिप्रदस्त्वमे सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वमहि सततं मोदकप्रिया सिन्दूरावरणस्ति च पूजितो वरदायक इदं गणपतिस्तोत्रं यः पठेत् भक्तिमानः तस्य देहं च गेहं च स्वयं लक्ष्मीना वञ्चति ॐ दादे दादो कीर्तिलो शोकहारी दुर्भाग्यनाशन प्रतिवादी मुखस्तम्भो रुष्टचित्ता प्रसादन बोले श्री गदानंद भगवान की जय।